यांते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुरेक्षपे पशूनामुपयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु सश्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यांते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुरेक्षपे पशूनामुपयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु सश्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यांते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुरेक्षपे पशूनामुपयादति गर्दपे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रू पुनः प्रतिहरामितां यांते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या
यश्चाकारणशशा कर्तु सश्रे पद्मंगुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधे नाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मिक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु सश्रे पद्मंगुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधे नाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मिक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुपुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामि ताम् अफर्तनाजभारैना तां पथेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु सश्रे पद्मंगुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इंद्रस्तं हन्तु महता बधे नाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मिक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुरेक्षपे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामि ताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु
सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शश्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधे नाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरेकशफे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शश्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधे नाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरेकशफे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते कृत्यां कूपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शश्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधे नाग्निर्विद्यत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरेकशफे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं वनराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते
अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरेकशफे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं व नराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया यान्ते चक्रुरामे पात्रे यां चक्रुर्मीक्षधान्यके आमे मांसे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरुक्वाका वजे वायां कुरीरिणी अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुरेकशफे पशूनामुभयादति गर्दपे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्मूलायां वल्गं व नराच्यां क्षेत्रे कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुर्गार्हपत्ये पूर्वाग्नावुदुच्चितः शालायां कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसभायां यां चक्रुरधिदेवते अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते कृत्यां कुपे वदतु श्मशाने वा निच्छग्नु सद्मनि कृत्यां यां चक्रु पुनः प्रतिहरामिताम् यान्ते चक्रु पुरुषास्ते अग्नौ शङ्खसुखे च यां म्रोकं निर्दाहं क्रव्यादं पुनः प्रतिहरामिताम् अफर्तनाजभारैना तां पचेतः प्रहिन्मसि अधीरो मर्याधीरेभ्य संजभारा चित्त्या यश्चाकारणशशा कर्तु शस्त्रे पद्मङ्गुरीं चकार भद्रमस्मभ्यम्बगो भगच्छद्भ्यः कृत्यां कृतं वल्गीनं मूलीनं शपथेपेयम् इन्द्रस्तं हन्तु महता बधेनाग्निर्विद्युत्वस्तया देवराजसेव्यमानपावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं
कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं तितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीशङ्कराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम् देवराजसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं तितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् इति श्रीशङ्कराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम् देवराजसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं तितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे
रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्। देवराज्यसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमाधिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे। धर्मसेतुपालकं स्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे। रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्। देवराज्यसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्। देवराज्यसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमाधिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे। धर्मसेतुपालकं स्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे। रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्।
इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं संपूर्णम्। देवराज्यसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं तितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथकालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथकालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाग्रिसन्निधिं ध्रुवम्। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं संपूर्णम्। देवराज्यसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं तितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथकालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथकालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाग्रिसन्निधिं ध्रुवम्। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं संपूर्णम्। देवराज्यसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथकालभैरवं भजे।
भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं थितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्। देवराज्यसेव्यमानपावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्दितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं थितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्। देवराज्यसेव्यमानपावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्दितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं थितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं
काशिकापुरादिनाथ कालभैरवं भजे अट्टहास भिन्न पद्मजाङ्गकोश सन्ततिं दृष्टिपात नष्ट पापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाग्रिसन्निधिं ध्रुवम् इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम् देवराजसेव्यमान पावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथ कालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठं स्फितार्थदायकं त्रिलोचनं कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरं काशिकापुरादिनाथ कालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं काशिकापुरादिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं थितं समस्तलोकविग्रहं विनिक्वनं मनोज्ञहेम किङ्किणीलसत्कटिं काशिकापुरादिनाथ कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथ कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यम् अद्वितीयम् इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कराळदंष्ट्रमोक्षणं काशिकापुरादिनाथ कालभैरवं भजे अट्टहास भिन्न पद्मजाङ्गकोश सन्ततिं दृष्टिपात नष्ट पापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमलिकलन्धरं काशिकापुरादिनाथ कालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाग्रिसन्निधिं ध्रुवम् इति श्री शंकराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्।